चत्वारिंशत् शुक्रवारैः महाश्री तथा तस्य जायते। यह एवं मुक्तेन विधानेन यह श्रीसूक्तोक्त ऋचानाम् अनुष्ठानादिकं करोति। यद्वा स्वातन्त्र्येण सम्पूर्णस्य श्रीसूक्तस्य जपादिकं करोति तस्य एवं विधः फलं प्रोक्तं क्व आगमेषु आगमशास्त्रे। तो ऋष्यादिनाथ न्यासः आद्यस्य तदनन्तरं षष्ठ ऋचापर्यन्तं तदनन्तरं सप्तमीं ऋचामारभ्य चतुर्दशपर्यन्तं भिन्नं भिन्नं भवति। तत्तत् और ऋषि छंद इत्यादि न्यासः और शक्ति कीलकम बीजम शक्ति ही कीलकम अर्थात हिरण्यवर्णामिति ऋग्बीजम कांसोस्मीति शक्ति और कांसोस्मीति शक्ति इति श्री अग्नि देवता श्रियः अग्निश्च देवता तत् सर्वत्र एवमेव भवति। आनंदकरतमचिक्लीद इंद्रासुतेभ्यः शक्तिभ्यः ऋषिभ्यः शिरसि प्रस्तारपङ्क्तिश्छन्दसे नमः मुखे श्रियग्निभ्यां देवताभ्यां हृदि हिरण्यवर्णामिति ऋग्बीजाय गुह्ये कांसोऽस्मीति ऋक्शक्तये नमः पादयोः। तो अत्र देव्याः ध्यानं मत कथं भवति? अरुणकमलसंस्थां तद्रज पुञ्जवर्णा करकमलधृतिहिष्ठा भीतियुग्माम्बुजा च मणिमुकुटविचित्रालङ्कृता कल्पजातै भवतु भुवनमाता सन्ततं श्रियै वः। यदि अस्मत् आत्मनेपदं तत्र श्रियै नः और आशिषः श्रियै वः। अरुणकमले अरुणवर्णे कमले स्थिताः अरुणकमलस्य रजः किञ्जल्क सदृशं यस्य तस्य पुञ्ज सदृशं यस्य वर्ण आभा भवति तादृशी भगवती दोर्भ्यां करकमले इष्ट अभीति अर्थात वरद वराभय मुद्रा द्वयं धारयति और दिव्य अर्थात चतुर्भुजा भगवती अत्र ध्यायते। श्री सूक्तस्य अधिष्ठात्री देवी चतुर्भुजा वर्तते। द्विभिः अम्बुजयुग्मं द्विभिः वराभयदानकरा मणिमुकुट विचित्रालंकृता कल्पजाते जातैः जाले इत्यपि पाठभेदः भवतु भुवनमाता सन्ततं श्रीः श्रियै वः। तो आरभ्याच्छां प्रतिपदमथ प्राप्त दीक्षो वियुक्तः। अच्छा शुक्ल पक्ष। तो प्राप्त दीक्षः अत्र सर्वत्र दीक्षितस्य एव अधिकारः। तो पुरा द्विजः इति पदस्य व्याख्यानावसरे विवरणकारेण प्रोक्तं तत्र प्रायशः द्विजस्य ब्राह्मणस्य एव श्रीसूक्तानुष्ठाने वर्तते अधिकारः। तो तत्र सम्यग् संस्कृतस्य संध्यादि निरतस्य संध्यावन्दनादि परायणस्य एव अस्य अनुष्ठाने अधिकारः वर्तते इत्यपि भङ्ग्या सूच्यते। आरभ्याच्छां प्रतिपदा लब्धदीक्षः प्राप्तदीक्षो तनुवङ्गीभिः वियुक्तः। तो अत्र यावत् तस्य अनुष्ठानं भवति तावत् योषित प्रसंगः न क्रियते गृहस्थ व्यवाय धर्मे न प्रसज्यते इत्यपि ये तत्र भङ्ग्या भवत्येव। नत्र यावत् दीक्षा भवति तावत् योषितादिभ्यः उपरतः स्थीयते। तनुविमलवासा तनुवङ्गीभिः वियुक्तः विमलवासः अतीव स्वच्छ निर्मलवासांसि अनाहते वाससी धार्यते। तात आपणात् यत् वासांसि अपि यथोक्तविधानेन प्रक्षालितानि रजकस्य गृहात् प्रक्षालितं वा तत्र किं भवति मण्ड इत्यादि युक्तं वा नीलीयुक्तं वा वस्त्रं न धार्यते। आपणात् क्रीत्वा तत्र साक्षात् न धार्यते। तं प्रक्षाल्य तो प्रागुदग्र इत्यादि दिक्षु यथा विहितं तथैव प्रसार्य धार्यते। ये डोर इत्यस्मिन् लम्बायमानं धौतवस्त्रम् अपि न धार्यते। तदेव प्रोक्तं विमलवासाः सुधौतद्विजाढ्यः।
द्विजाढ्यः द्विजः दन्तपङ्क्तिः सुधौतद्विजाढ्यः सुधौतद्विजाढ्यः अर्थात सम्यक् विहितवृक्षेभ्यः यस्य वृक्षेभ्यः यतो हि दुर्वाससां यस्य मुखे दन्तेषु यस्य मलम् उपचितं मुखे दुर्गन्धि आयाति नख इत्यादीनि इत्यादिषु यस्य मलं वर्तते तस्योपरि श्रियः कृपा न भवति यदि स्वच्छ विमलं धार्यते तो द्विजः द्विजाढ्यः द्विजयस्य अष्टादशाङ्गुलाः दशाङ्गुलः विहितवृक्षस्य किं दन्तकाष्ठम् आहृत्य विधिपूर्वकं प्रार्थ्य मुझे ये भोवी भट्ट जी कथं प्रार्थ्यते इति ज्ञायते भवता दन्तधावनं कथं स्वीक्रियते वृक्षेभ्यः नीम नहीं वृक्षं सम्प्रार्थ्य एकस्तु वैदिकानां तु भवति अन्नाद् व्यूह यद्भग्भङ् इति मन्त्रेण और आगमिकानां भवति आयुर्विद्या यशो वर्चम प्रजा पशो वसूनि च ब्रह्मप्रज्ञां च मेधां च त्वं मेधेहि वनस्पते एवं वनस्पतिं सम्प्रार्थ्य दन्तकाष्ठं स्वीकृत्य अष्टाङ्गुलपरिमितं ब्राह्मणस्य षोडशाङ्गुलं क्षत्रियस्य द्वादशाङ्गुलं वैश्यस्य षडङ्गुलं यथाविमतं वा शूद्रस्य एवं तत्तद्वर्णानुरूपं मान वर्णानुरूपं दन्तकाष्ठं स्वीकृत्य तेन दन्तानां घर्षणं कृत्वा शोधनं क्रियते इत्येवस्य सुधौतद्विजाढ्यः सुधौतद्विजाढ्यः इति अत्र केवलं तन्मनस्य विशिष्टतया अर्थः न कृतम् धौतद्विजाढ्यः तस्य रिल्लेखया दन्तचर्वणं काष्ठादेक दन्तकाष्ठं सञ्चर्व्य तस्य द्वेधा विभज्य जिह्वा शोधनम् अपि कृत्वा गण्डूषान् यथोक्तसङ्ख्या गण्डूषादिकं कृत्वा भवति मुखशुद्धिः तेन शुद्धेन मुखेन भगवत्याः श्रियः मन्त्राणाम् उच्चारणं जपः वा क्रियते तो उच्चारणं जपः इत्यादिकं तस्य पूर्वं किं कुर्यात् पद्मा सपद्मवर्णा पद्मास्थार्द्रा च तर्पयन्त्यविधा तो तदनन्तरं पद्मा पद्मवर्णा पद्मस्था आर्द्रा तर्पयन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यो भगवये श्रियम् इति ऋचायाः अर्थम् आदाय अत्र आवरणपूजा विधानं वर्तते तो एवं विधः अस्य मन्त्रः भवति यन्त्रम् एवं विधा भवति तत्र द्रष्टुं शक्यते भवदादिभिः यस्मिन् सा एवं सर्वादौ बिन्दुः तस्य मध्ये श्रीबीजं तत्र अष्टदलं तस्य बहिः वृत्तत्रयं तो अष्टदले बिन्दौ लिख्यते श्रीबीजम् और अस्य हृदयाय नमः शिरसि स्वाहा शिखाय षट् कवचाय तत्र पद्मवर्णा पद्मस्था आर्द्रा तर्पयन्तीं तृप्ता ज्वलन्ती स्वर्णप्राकारा इति अष्टदलेषु लिख्यते तदनन्तरं अष्टदले द्वितीयावरणे प्रथमावरणे एवं द्वितीयावरणे तृतीयावरणे इन्द्राग्नि यम निरति वरुण वायु इत्यादि दिक्पालाः तस्य बहिः एतत् प्रथमे आवरणे प्रथमभूक् चक्रे इन्द्रादीनां तस्य अग्रे येषाम् आयुधानाम् अर्चना क्रियते विवरणं तो प्रतिदिनं पञ्चदश ऋचाणां यतो हि षोडशी ऋचा भवति किं भवति फलश्रुतिः षोडशी ऋचा फलश्रुतिः भवति षोडशी ऋचा किं भवति तथामायालक्ष्मीस्यां विरं प्रभुतं यः शुचि प्रेतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशरचं च श्रीकामः सततं जपेत् षोडशी ऋचा फलश्रुतिः भवति अत एव पञ्चदश ऋचात्मकं श्रौतं श्रौतं नाम ये ऋक्परिशिष्टे वर्तते मूलसंहितायां नास्ति ऋक्परिशिष्टे
तो ऋक्परिशिष्टान्तर्गतानां बहूनां सूक्तानाम् एवं यथा हि ये किं दुर्गासूक्तम् अविवर्तते यादवेदसी सुनुवां सोमराति तो निधात वेदः सन प्रषदुर्गानुषा नावेशद तामग्निवर्णां तपसा ज्वलन्तीं वैरोचिनीम् इति ऋक्परिशिष्टे वर्तते। नारायण महानारायणीयं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवं विश्वं नारायणं हरिं ये नारायणीयम् अपि ऋक्परिशिष्टे वर्तते। तो ऋक्परिशिष्टे यानि सूक्तानि सन्ति तेषां विनियोगः अपि अन्यत्र सूक्तादि अस्य वामादि सूक्तवत् एव भवति। येषां महात्म्यम् अपि तथैव भवति। अस्य भिन्नशाखान्यायेन येषामपि ऋगादिवत् सूक्तादिवत् एव येषाम् अनुष्ठानप्रकारः येषाम् अधिकारादि अर्थित्वादि यथावत् वरीवर्ते। उद्वासनम् अन्नघृताभ्यां जुहुयात् अनुदिनमष्टोत्तरशतं मंत्री। तो अष्टोत्तरशतं पंचदशभिः अर्थात एतेषां मते सम्पूर्णस्य सूक्तस्य पंचदश सूक्तेन एका एव आहुति प्रास्यते। अन्नघृताभ्यां जुहुयात् अनुदिनम् अष्टोत्तरं शतं मंत्री। आवाहनासना अर्घ्य पाद्याचमन मधुपरकसेकानि वासोभूषण गंधान् सुमनोयुक्त युतधूप दीप भोज्यानि सोद्वासनानि कुर्यात् भक्तियुक्तः पंचदशभिः अथ मनुभिः। ये षोडशोपचारेण तत्र आवाहन आसन इत्यादीनां षोडशोपचाराणि पंचदशर्घ्यभिः कुर्यात्। तो अनुदिनं मंत्री अन्नघृताभ्याम् अष्टोत्तरशतं जुहुयात्। अथ भक्तियुक्तः पंचादशभिः मनुभिः एवमपि कुर्यात्। तत्र पन्नौ वा भगवतीम् आराधयेत् पृथग् वा सुवर्णमयीं प्रतिमायां वा भगवतीम् आवाह्य स्थापयेत्, पूजनं कुर्यात्। अष्टोत्तरशतं मंत्री सूक्तानां सप्तवारजपान्ते अन्त्यस्य सूक्तस्य तिरावृत्तिर्विवक्षिता मंत्रीति। तो प्रकारान्तरेण आदौ पंचदश ऋग्भिः आवाहनादिकं कृत्वा तदनन्तरं सप्त प्रत्येकेन सप्तपर्यन्तं सप्तऋचापर्यन्तम् एकशत पंचाधिक एकशत आहुतयः दीयन्ते। और अंतिमया ताम्बावः जातवेदो पंचदशमी ऋचया त्रिवारम् आहुतिः दीयते। एवम् आहत्य अष्टोत्तरशत आहुतयः दीयन्ते। तत्र प्रत्येकेन इति उक्तं। प्रत्येकेन अर्थात् हिरण्यवर्णाम् इत्यादि आरभ्य सप्तभिः सप्तभिः एकैका आहुतिः दीयते। सप्तवार जपान्ते अन्त्यस्य सूक्तस्य त्रिरावृत्तिर्विवक्षिता भवति। तो अत्र जपेपि एवमेव विधानं वर्तते। सप्तवार जपान्ते सूक्तानां ये प्रथमस्य तदनन्तरं सप्तपर्यन्तानां तदनन्तरं चतुर्दशपर्यन्तानां पंचाधिक एकशतवारम् आहुतिः अर्थात जपेन आहुतिः दीयते प्रति ऋचायान्ते स्वाहापूर्वकं। तो मतान्तरे अत्र प्रणवः आदौ न प्रयुज्यते और कश्चित् प्रयुञ्जीत चेत् श्रीबीजं एव तावत् प्रयुज्यते। पंचदशमी ऋचया पुनः त्रिवारम् आहुतिः दीयते। एवम् आहत्य अष्टोत्तरशत आहुतिः दत्वा देव्याः विसर्जनं क्रियते। व्यस्तैरपि च समस्तैः पूजायां संयतात्मकः सिद्ध्यै पदमैर्बिल्वसमितिभिर्पयो अन्धसा सर्पिषा च क्रमात् जुह्यात्। समस्तैः व्यस्तैः समस्तैरित्यत्र चतुर्दशभिः हिरण्यवर्णाम् इत्यारभ्य आर्द्रां पुष्करणीं पुष्टिम् इति वर्यन्ते हि निवेद्य अन्तं दत्वा श्रीबीजेन चतुर्दशेनैव गण्डूषोपचारादिकम् अर्थात् चतुर्दश ऋग्भिः नैवेद्यं समर्प्यते। तदनन्तरं चतुर्दशेनैव वा
गण्डूषात् वैकल्पिकेन चतुर्दशेन गण्डूष उपचारादिकं गण्डूषाः मुखवासार्थं ताम्बूलं करोद्वर्तनम् इत्यादिकं समर्प्य समस्तेन श्रीसूक्तेन पुनः श्रीसूक्तं जप्त्वा प्रदक्षिणा नमस्कारादिकं विधाय शेषं श्रीबीजेन अन्यत् सर्वं श्रीबीजेन श्रीबीजेन नमः श्रीं श्रियै नमः इति नमस्कारान्तेन उद्वासनादिकं कुर्यात्। पद्महोमे अष्टोत्तरशतजपः पूर्ववत् सर्वाणि वा सूक्तानि अष्टोत्तरशतं जप्यानि। तो पूर्ववत् सर्वाणि वा सूक्तानि अतः आहत्य हिरण्यवर्णम् इत्यादि आरभ्य ताम्मावाजातवेदो इत्यादि पर्यन्तं वा वैकल्पिकेन अत्र त्रिप्रकाराः तत्र विधानानि सन्ति। पूजायां कोपर्यन्तं जातम् इतः पूजायां व्यस्तैरपि च समस्तैः पूजायां संयमात् संयतात्मकः सिद्ध्यै पदमैर्बिल्वसमद्भिर्पयो अन्धसा सर्पिषा क्रमात् जुहुयात्। श्रवणम् अग्रे पठ्यताम् भट्टमाभाग। एकैकं त्रिशतं द्वादश्यां भोजयीत विप्रांश्च। एवं ब्राह्मण भोजनम् अपि अस्यङ्गत्वेनैव स्वीकृतम्। जपः होमः मार्जनं तर्पणम् इति अवचनेनैव उवाच तत् स्वयमेव अधिगन्तव्यं। मार्जनं तर्पणं मार्जनं ब्राह्मणभोजनं षडङ्गोपासना भवति। सर्वेषाम् एव मन्त्राणां षडङ्गोपासना भवति। जपो होमः तर्पणं च मार्जनं विप्रभोजनम् और दीपदानं। तो तत्र अत्र केवलं दिङ्मात्रं वर्तते। पुनश्च उक्तं लब्धदीक्षाः। तो येन गुरुणा दीक्षिताः तेनैव अवशिष्टं तेनैव अवशिष्टं ज्ञापितव्यम्। तदा पुस्तकेभ्योऽधीत्य न क्रियते इत्यपि अग्रे वक्ष्यति। पूर्वं च उक्तम्। एवम् एकैकं त्रिशतं द्वादश्यां भोजयेत् विप्रांश्च। त्रिशतं शतत्रयं शतत्रयम् इति कृत्वा एकैकं त्रिशतं द्वादश्यां ब्राह्मणभोजने एकया ऋचया एक ऋचया एकं ब्राह्मणं द्वादश्यां एकैकया ऋचया एकैकं शतम् एकैकं त्रिशतं क्रमात् कुज्जुह्यात्। अच्छा, तो ये होम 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 इत्यनेन अस्य अन्वयः क्रियते। तो एकैकं त्रिशतं द्वादश्यां त्रिशतं क्रमात् जुह्यात् इति अनेन अन्वयः। एकैकं त्रिशतं द्वादश्यां भोजयीत्। द्वादश्याम् एक त्रिः और एकशतवारं एभ्यः होमः क्रियते और भोजयीत विप्रांश्च। विप्रांश्च भोजयीत चकारेण विप्राणां भोजनम् अपि कारयेत् इति अनेन सूचितं। तत्र एकैकं त्रिशतम् इति विप्राणां संख्या अत्र नाभिप्रेतम्। कानि पुष्पाणि ग्राह्यानि? मंदार मंदार आक कुंद कुमुद कुमुदक नंद्यावर्त। नंद्यावर्त ये तगर इति नामधेयः लिखितम्। नंद्यावर्ता अवर्त्य मालती जाति कल्लार पद्म रक्तोत्पल केतकी चंपकादयो ग्राह्या। भगवत्याः श्रियः अर्चनायाम् एतानि पुष्पाणि स्वीक्रियन्ते।
परिषिञ्चेत् त्रिषु नित्यं सूक्तैस्तैः स्नानकर्मणि। परिषिञ्चेत्, इदानीं परिषिञ्चेत् इत्यनेन यतो हि स्नानकर्मणि इति लिखितं, तो स्नानकर्मणि भगवत्याः स्नानकर्मणि परिषिञ्चेत्, देव्याः स्नानं स्नपने यद्वा स्वयं स्नानकाले आत्मानं परिषिञ्चेत्। त्रिशो नित्यं सूक्तैः तैः स्नानकर्मणि आत्मानम् अविषिञ्चेत्। आदित्याभिमुखो जप्यात् यावत् तावत् च तर्पयेत्। तदनन्तरम् आदित्यादि सूर्याभिमुखः भूत्वा और सूक्तैः अर्थात् हिरण्यवर्णाम् आरभ्य यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विषेयं गावो दास्योस्यां गावो दास्यो अश्वान् विन्देयं पुरुषानहम् इत्यन्ते हि तर्पणं कुर्यात्। एभ्यः एव स्नानं कुर्यात्, एभ्यः एव तर्पणं कुर्यात्। अर्चयेद् विधिनानेन दिनशो जुह्यात् त्रिषः यः करोति षण्मासं सोऽसौ स्यादिन्दिरापतिः। अस्य किं फलम्? यह विधिपूर्वकम् अनेन विधिना यह न्यासम् आरभ्य और पूजनं पर्यन्तम् और ऋचानां न्यासादिकं विधाय जपं कुर्वाणः स्थितः और यह जपः कुर्वन् अस्य होमादिषु ब्राह्मणभोजने निरतः तस्य षण्मासाभ्यन्तरे स योऽसौ स्यादिन्दिरापतिः, स साक्षात् श्रियः पतित्वं प्राप्नोति, अर्थात् साक्षात् विष्णुसायुज्यं वा प्राप्नोति। ये सर्वाधिका श्री विष्णोरेव भवति, अतएव स अपरः विष्णुः जायते। उद्बुद्धमात्रे नलिने नवनीतं विनिक्षिपेत् सकर्णिके सकृञ्जल्कोदरे पत्रान्तरालये पुनस्तत्पद्ममुद्धृत्य सुसमित्थे विभावसौ जोह्यात्यन्त्ययाथर्चा शतमष्टोत्तरं शपं जपन्। अन्तिमेन अन्तिमऋचा अस्मिन् पक्षे 15 ऋचा पक्षे अन्तिमः भविष्यति। अन्तिमा ऋचा का भवति? सूर्यां हिरण्यलक्ष्मीं जात तामावाह जातवेदो लक्ष्मीमनपगामिनी। पुनस्तत्पदमुद्धृत्य इदानीं श्वः भूते नलिनी कमलदलम् उत्फुल्लं भवति। तस्मिन् अर्थात् विकसमाने पदमे पदमस्य अभ्यन्तरे नवनीतं निक्षिपेत्। नवनीतं दत्वा तदनन्तरं कर्णिका सकिञ्जल्क उदरे तम् उत्पाट्य ततः निस्सार्य सकिञ्जल्कोदरे पत्रान्तरालये पुनस्तत्पत्रं पद्मम् उद्धृत्य सुसमिद्धे तत्र विधिपूर्वकम् अग्नेः समाधानादिकं कृत्वा तस्मिन् इदमुकाष्ठं दत्वा किं कुर्यात्? तस्मिन् हुनेत, तस्मिन् होमं कुर्यात्। पुनस्तत् पद्ममुद्धृत्य सुसमिद्धे भावसो जुह्यात् अन्त्यया ऋचया। तो अन्त्यया ऋचया अष्टोत्तरशतवारं ये अष्टोत्तरशतवारम् अन्त्यां ऋचां जपन् होमं कुर्यात् इति वास्य अर्थः। यद्वा ताभावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषाणहम् इत्यस्य अष्टोत्तरशतवारम् एनम् अनया ऋचया अष्टोत्तरशतवारं होमं कुर्यात्, होमः कुर्यात्। तो सर्वान्ते अष्टोत्तरशतवारम् अस्य जपः क्रियते। अन्तिमां ऋचाम् अष्टोत्तरशतवारं जप्त्वा तदनन्तरम् एकवारं तस्याः कलिकायाः होमः क्रियते। एवं 44 शुक्रवासरे हवनेन साधकः महाश्रियं प्राप्नोति, महालक्ष्मीं प्राप्नोति। द्वितीयं कांस्योऽस्मि इत्यस्य विधानं वर्तते। कांस्योऽस्मि तनया सम्यग् 11 घृताहुतिः षण्मासं जुह्वतु नित्यं
भूयात् प्रायो महेन्द्रा। एकादश घृतेन एकादश सम्यग् नाम घृतस्तस्य घृतस्य संस्कारादिकं कृत्वा एकादशवारं यदि षण्मासपर्यन्तं कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं त्रितां त्रवयन्तीं पदमे स्थिरां पदवर्णां तामिहो भवे श्रियं स्वाहा। अनेन मन्त्रेण यदि एकादशवारं षण्मासपर्यन्तं होनेत जुहुयात् तो स तु महत् महतीं श्रियं प्राप्नोति। भूयात् प्रायो महेन्द्रा। महेन्द्रा इत्यस्य को अर्थः महेन्द्रा भूयात् अर्थात अत्यधिकः धनवान्। महत् इन्दिरः महा च इन्दिरा च महेन्द्रः। महत् इन्दिरः स आढ्येषु अपि अन्यतमः भवति। श्रीलक्ष्मीर्वरदा विष्णुपत्नी च वसुप्रदा हिरण्यरूपा सस्वर्णा मालिनी रजस्रजा। पट्यदान जी, बॉबी भट्ट जी। जी स्वामी कहना। तो खटपट सुवर्ट श्रीलक्ष्मी वरदा विष्णुपत्नी स वसुप्रदा हिरण्य रूप सस्वर्णा मार्नीरगितजा ससुवर्ण गृहा स्वर्ण पाकारा पद्मवासनी गुमा पत्नकोट प्रिया मुक्ता पदा अलंकारा तथा सूर्या चंद्रा बिल्लो प्रियेश्वरी भुक्ति प्रपूर्वा मुक्तिश्च विभूत्यध्री समृद्धया तुष्टि पुष्पे च धनगा तथान्या तो धनैकरी शुद्धा संभोगिनी भोगताप्ते धाप्ति विदाप्तिगे द्वात्रिशदेता श्रीदेव्या ये मंत्रा समुदीरिता तारादिगा नमोन्ताश्च तेरर्चा सुबलिम हरे तर्पे महादेव जिनादो मंत्रवित्तमा रुद्रवित्तवः। ये प्रथमः मन्त्रः किम् अस्य तारपूर्वकं नवोऽन्तम् और षष्ट्यन्तं वा। तो तत् कथं भविष्यति? ओम श्रियै नमः, ओम लक्ष्म्यै नमः, ओम वरदायै नमः, ओम विष्णुपत्न्यै नमः, ओम वसुप्रदायै नमः, हिरण्यरूपायै नमः, स्वर्णमालिन्यै नमः, रजस्रजायै नमः, सुवर्णगृहायै नमः, स्वर्णप्राकारायै नमः, पदवासिन्यै नमः। ये कथं भवति? ये पठ्यतां तारादिका नमोऽन्ताः। तारादिका नमोऽन्ता पद्महस्तायै नमः, ओम पद्मपूर्वप्रियायै नमः, ओम मुक्तपदादि काये पदाद्य मुक्तपदायै नमः, ओम अलंकारायै नमः, ओम सूर्यायै नमः, ओम चंद्रायै नमः, ओम बिलुप्रियेश्वर्यै नमः, ओम भुक्त्यै नमः, ओम प्रपूर्वा भुक्ति मुक्तिश्च प्रपूर्वायै नमः, ओम मुक्त्यै नमः, ओम विभूत्यै नमः, ओम समृद्ध्यै नमः, रिद्धि रिद्ध्यै नमः, विसमृद्ध्यै नमः, ओम तुष्ट्यै नमः, ओम पुष्ट्यै नमः, ओम धनदायै नमः, ओम धनेश्वर्यै नमः, ओम श्रद्धायै नमः, ओम संभोगिन्यै नमः, ओम भोगदात्र्यै नमः, ओम धात्री विधात्र्यै नमः। द्वात्रिंशदेता श्रीदेव्या ये मंत्रा समुदीरिता तारादिका नमोताश्च एभ्यः भगवत्याः सुवर्णहाटकादि प्रतिमासु यद्वा वह्नौ यद्वा यत्र क्वापि श्रियः विग्रहादौ यन्त्रादौ अनेन द्वात्रिंशत् नामभिः तारपूर्वं नमोन्तैः और ङेन्तैः चतुर्दशी युक्त चतुर्थी विभक्ति युक्तैः अर्चनां कुर्यात् और एभ्य एव तैरर्चासु बलिं मारेत्। बलिं दद्यात् तर्पये च महादेवीं दिनादौ मन्त्रवित्तमः। दिनादौ श्वभूते तर्पणादिसमयेऽपि एभ्य एव मन्त्रे द्वात्रिंशत् मन्त्रेभ्यः भगवत्याः तर्पणम् अपि कुर्यात्। नाभ्यक्तो इदानीम् अस्य यः श्रियः श्रीम् उपासते तस्य किं कार्यं किं भवति, तस्य नियमाः के तत्र नियमाः येषाम् उल्लेखः इदानीं भवति। नाभ्यक्तो अद्यात् तैलाभ्यङ्गानन्तरं भोजनं न कुर्यात् यावत् स्नानं न कुर्यात्। अभ्यक्तः तैलाभ्यक्तः भोजनं न कुर्यात्। तो तैलाभ्यक्तः अर्थात यत् एकवारं तैलाभ्यक्ते तैलाभ्यङ्गे सति तद्दिनं भोजनं न कुर्यात् इति न, यावत् स्नानं न भवति। तैलाभ्यङ्गे चिताधूमे मैथुने किं भवति?
तावत् चाण्डालसदृशः यावत् गंगां न पश्यते, यावत् गंगां न पश्यते। तो एषु कर्मसु येषाम् अनन्तरं स्नानादिकं विधाय तदनन्तरं भोजनं कुर्यात्। नाभ्यक्तोद्यात् न नग्नः सलिलमवतरेत्। नग्नः वस्त्रादिरहितः जलं नावगाहयेत्। न स्वपेद् वा अशुचिः अपवित्रः सन् शयनादिकं न कुर्यात्। तत्र अस्माकं क्रमे तु वर्तते सुप्रक्षालितदर्भास्तीर्णासनशयनः। स्वपेद् वा अशुचिः स्वयम् अशुचिः शयनं न कुर्यात्। अशुद्धावस्थायाम् उच्छिष्टेन मुखेन वा और अशुचि शय्यायां शयनादिकं न कुर्यात्। तत्र सुप्रक्षालितदर्भास्तीर्णासनशयनं सन्ना नाभ्यञ्जना अभ्यञ्जान्नेव चात्यात् तिलरुहलवणे केवले नैव दोषान्। तो सन्न नाभ्यञ्जात् नेव चात्यात् तैलादिभिः अस्य नाभ्यञ्जात् नैव अभ्यज्य अर्थात तैलमर्दानन्तरं शयनं न कुर्यात् यद् अपवित्रावस्थायां यद्वा नाद्यात् भोजनं न कुर्यात् एतान् नाश्नीयात् न दोषान् न भ्यज्य। दोष नाम ये हरिद्राचूर्णं हरिद्राचूर्णम् इत्यस्य हरिद्राचूर्णं लवणं तैलम् इत्यादीनां दुष्टानां प्रतिषिद्धानां मुखे लेपनं न कुर्यात्। हरिद्राचूर्णस्य ये तत्र केवलं हरिद्राचूर्णस्य त्रिविधानं भवति। अष्टविधस्थाने मङ्गलस्नाने दधिः सर्षपतैलं हरिद्राचूर्णम् इत्यादिभिः यद् उपलेपनं क्रियते तस्य निषेधः नास्ति। केवलं हरिद्राचूर्णमात्रेण मुखं न उपलिम्पेत्। हरिद्राचूर्णं मुखे न लिम्पेत्, लेपनं न कुर्यात्। लवणं तैलम् और तैलनिर्मितं भोजनं केवलं नाद्यात्। केवलं लवणं नाद्यात् और केवलं तैलम् अपि केवलं न पिबेत्। तैलं न पिबेत् और केवल तैलनिर्मितं भोजनम् अपि केवलं न स्यात्। भोजनेन सह यदि परिवेश्यते तर्हि एव स्नीयात्। एकलं केवलं तावदेव भोजनं न कुर्यात्। तस्यैव भोजनं न कुर्यात्। द्रोणान्नो धारयेत् के द्रोणः द्रोण भवति देशभाषायां दोना इति पदवाच्यम्। यद्वा द्रोणपुष्पी पुष्पं द्रोणपुष्पी फले पुष्पार्कीर्तिता ये भावनिकुण्ठो गुडुचि इति पदवाच्यम्। यद्वा द्रोणान्नोधारे द्रोणः ये दोना इति पदवाच्यं हस्ते न वहेत्। द्रोणान्नो धारयेत् अनृतं न वदेत्। न वक्त्रे लिम्पेत और अनृतम् अपि न वदेत। अनृतं तत्र वाचः सत्यमशीमहि इति उक्त्वा भगवत्या पुरतः प्रार्थ्यते वाचः सत्यमशीमहि। यदि मृषावादः सन् तर्हि तु भूय एव विप्लवः दोषान् मृषावादः न कुर्यात्। वक्त्रे लिम्पेद वदेन्न नृतमपि मलिनः स्यान्न बिल्वाम्बुजनमः। तो तत्र वक्त्रे वक्त्रे तत्र दोषान् हरिद्राचूर्णादिकं न लिम्पेत्। वाचा अनृतं न वदेत्।
मलिनः न स्यात्। यस्य दंत मुख वस्त्रांसि शुद्ध अर्थात विमलानि सन्ति तत्रैव श्री निवसति अन्यत्र न। यदि तत्र यतापि मालिन्ये सति श्री रुष्टा जायते अनर्थं न उच्यात् कथं न उच्यात् कथं कथं न वदेत यतो हि भद्रैषां लक्ष्मीर्निहिताधिवाचि वाचि लक्ष्म्या निवासः भवति ये ये मृषा वादिनः तेषु लक्ष्मी न तिष्ठति। न बिल्वाम्बुजन्मद्रोणान्नो धारयेत्। बिल्व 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 वृक्षम अम्बुजन्म अर्थात कमल पुष्पम और अम्बुजन्म द्रोणान् द्रोण कश्चित् पुष्प विशेषः अस्य हिंदी अनुवादकस्य मते गुरुचि इति वृक्षः और द्रोणान् अर्थात ये द्रोणः भवति दोना इति देशः लघुचम तान् न धारयेत्। के भुवमपि न वृथैव लिखेत् इन्दिरा धारयेत् के अर्थात एतान् न धारयेत् तेषां धारणं न कुर्यात् हस्तेन न वहेत् इत्यर्थः। के जले किमपि न लिखेत् के भुवमपि न वृथैव लिखेत् इन्दिरार्थी। तत्र श्लेषपाठे इन्दिरार्थी के जले वृथा न लिखेत्। तो यद् वृथा नाम यदानीं किमपि यन्त्रनिर्माणादिकं कृत्वा जलस्य अभिमन्त्रणं क्रियते तदानीं वरं लिखेत्। और यदानीं भूमौ अपि यदानीं मन्त्रोल्लेखः मण्डलादिनिर्माणं क्रियते तदानीं लिखेत् किन्तु वृथा न लिखेत् इन्दिरार्थी। यः लक्ष्म्याः आढ्यः भवितुमिच्छति तेन जले किमपि न लेखनीयम् और भूमौ अपि किमपि न लेखनीयम्। सुविमलचरितः स्यात् शुद्धमाल्यानुलेपा विमलचरितः एकः कीर्तिलक्ष्मी अपि भवति एवं विधा किमपि नाचरेत् येन तस्य परिवादः स्यात् सति पर्यवादे अपि लक्ष्मी नश्यते। केवल ये ब्रह्मश्री येन ब्रह्मश्री प्राप्तः स तु नैनं कृता कृते तपतः मुखाद् नीलं न वेति चक्रुः वेद आत्मज्ञमः पुरुषः किमहं साध्वगर्वं किमहम् असाध्वगर्वं किमहं साधुना अगर्वम् इत्यादि संकल्पविकल्पाः लब्धात्मज्ञानिनः आत्मज्ञस्य महापुरुषस्य न भवन्ति। साधकानां कृते एवं किमपि न करणीयं येन तस्य श्रियस्तस्य अपकीर्तिः स्यात् शुद्धमाल्यानुलेपः शुद्धमाल्यानुलेपः घृष्ट अनुलेपः तत्रापि परहस्तेन घृष्टं चन्दनं स्वीकार्यम्। एक स्वहस्तेन स्वहस्तेन निर्मितं किं वर्तते गन्धः स्वहस्त स्वहस्तघृष्टं चन्दनं नापितस्य गृहे क्षौरं शक्रस्यापि श्रियं हरेत्। स्वहस्तेन यच्चन्दनं घृष्यते तत् स्वयं न धारणीयम्। नापितस्य गृहे गत्वा यदि क्षौरसंस्कारः क्रियते तत् शक्रस्य इन्द्रस्य राज्यलक्ष्मीम् अपहरति। अतः शुद्ध माल्य अनुलेपन आभरण वसनदेहो शुद्धाभरण शुद्ध वासांसि मुख्यगन्धोत्तमाङ्गः। अत्र मुखे देह मुख्य इति इत्यस्य अर्थः अग्रे वक्ष्यति। मुख्यगन्धोत्तमाङ्गः शरीरे अलङ्कारादिभिः शरीरं नित्यं शरीरं सदैव अलङ्कृतः स्यात्। सुगन्धतैलादिभिः शरीरं सुन्दरं नखदन्त इत्यादीनां विष्णुभक्तः स्यात्। विष्णुभक्तिं विना विष्णोः श्री न निवसति विष्णुभक्तिव्यतिरिक्तेषु। विमलरुचिरशय्यः विमलरुचिरशय्यः सुरुचिपूर्णशय्यायां विमलरुचिशय्यायां तत्र शयनादिकं कुर्यात्। स्यात् चिरायेन्द्रियात् यः स्थिरां लक्ष्मीम् अनपगामिनीं लक्ष्मीम् इच्छति सः मलिने वस्त्रांभरणे और प्रस्तरणे उपस्तरणे वा शयनं न कुर्यात्।
इदानीं यः लक्ष्मीम् इच्छति सः न स्पृशेत। ईदृशीं न स्पृशेत नाम तां न गच्छेत्। दुष्टां कष्टान्वया यस्य पितृतः मातृतः यस्य अन्वयः सम्यक् न भवति, दुष्टां कष्टान्वयां कलह कलुषिता, यदीव कोपना सदैव कलहाय उद्यता भवति, मार्गदुष्टाम् अनिष्टां मार्गे यः मार्गदुष्टाम् अनिष्टां मार्गदुष्टां कुमार्गगामिनी अनिष्टकारिणी परेषाम् अनिष्टम् इच्छति, मार्गदुष्टाम् अनिष्टाम् अन्यासक्तां स नरोऽन्यसक्तः, ये अन्यासक्ताम् असक्ताम् उदासीनाम् अतिविपुला अतीव पीवरा अतीव गृहांगी अतीव खरवये अतीव गृहकायाः अतिरस्वाम् अतीव वामनाम् अतिदीर्घाम् अतीव प्रांशुकल्पाम् रोगार्तां रोगेण दुःखां भोगलोलां प्रतिपुरुषचलां ये अन्योन्यपुरुषं प्रति यस्याः प्रसक्तिर्भवति, राजकान्तां राजयोषितकल्पाम् अकान्तां यः उदासीनाः यः संसर्गं न इच्छति तादृशीं काकाक्षी भवति केकरा काकाक्षी यद्वा एकाक्षी एव काकाक्षी एकचारां यः एकाकी स्थातुम् इच्छति, ग्रहकुसुमयुतां एकचाराम् एकला यस्य यः एकाकी विहर्तुम् इच्छति और ग्रहग्रस्तां नाड़ीं कुसुमयुताम् अर्थात यह मलिनांबरां तादृशीं स्त्रीं न स्पृशेत, तेन श्री नश्यते। न स्पृशेदिन्दिरार्थी शान्तशश्वत्स्मितमधुरप्रुवा मधुर पूर्वाभिभाषी दयार्द्रो देवाचार्यात् एवं स्वश्रास्पृश्यः भोजनाच्छादनादिकम् और अन्यतस्य विस्तरः बहु वर्तते। श्रियः तत्र तृणान् न छिन्देत, उत्पलान् न खण्डयेत, दन्तनखादीन् तत्र दद्भिः नखान् न चर्वयेत, न ब्रूयात् परदूषणं न ब्रूयात्, और किं किं भवति श्रेयोऽर्थी श्रियः यः इन्दिरार्थी लक्ष्मी आढ्यः भवितुमिच्छति तेन अन्यत् किं किं न करणीयम्। शान्तः उच्छिष्टे भोजने पुनः घृतं दत्वापि श्री नश्यति। एवं श्री कथं नश्यति, तत्र ग्रन्थान्तरेभ्यः अधीत्य तच्चात्र प्रासंगिकं वर्तते। अत्र केवलं संक्षेपेण एतेषां मन्त्राणां यः अनुष्ठानं करोति, तेषाम् अनुष्ठानेन यः श्रियम् इच्छति तस्य प्रसङ्गः भवति। शान्तः स्यात्, लक्ष्मी श्रियः अर्थी यद्वा श्रीमन्त्राणाम् उपासकः शान्तः स्यात्, षट्स्मितमधुरपूर्वाभिभाषे। पूर्वाभिभाषी न स्यात्, पूर्ववक्ता ते अन्यान् वक्तुम् अन्यैः तेषां पुरतः वक्तुम् एव न शक्नुवन्ति। अन्यान् निवार्य यः स्ववार्तां स्ववाक्यस्थापिका, यदा धुन्धुली आसीत् स्ववाक्यस्थापिका लोके, तो स्मित मधुर पूर्वाभिभाषे यह माधुर्यपूर्वकं स्मेरपूर्वकं सदैव तादृशः हित मित सुष्ठु सार मितं मधु इति वचांसि येषां तादृशः भूयात्। दयार्द्रः स्यात्, कारुण्य पूर्णः, देव आचार्य अतिथि अग्नि एतेषां पूजा सपर्यायां निरतः, सदैव पुण्य आचरणे तस्य मतिः स्यात्, पुण्यशीलः, नित्यस्नायी, नियम तत्र त्रिश्रवणम्, अशक्तौ तु प्रातः स्नानमात्रम्। तो नित्यस्नायी
अर्थात त्रिश्रवणं कुर्यात् यद्वा एकवारं स्वभूते स्नानं तु नूनं कुर्यात्। नियमनिरतः यमनियमादिषु नियमादिषु निरतः स्यात्। प्रत्यगाशा मुखाशी, प्रत्यगाशा पूर्वाभिमुखः भवति उत्तराभिमुखः वा? प्रत्यगाशा प्रत्यङ्मुखः प्रत्यग पूर्वाभिमुखः भोजनं कुर्यात्। मंत्री यः एषु मंत्रेषु दीक्षितः वर्णाश्रमदृढरतिः तस्य वर्णधर्मे आश्रमधर्मे यः वर्णान् न स्वीकरोति सः आश्रमान् अपि न जानाति। अतः वर्ण एव केवलं न भवति। इदानीं केषाञ्चित् मते केवलं वयं ब्राह्मणाः वयं क्षत्रियाः वयं वैश्याः इत्येव स्वीक्रियते। वर्णाश्रमदृढमतिः भवति। चातुर्वर्ण्येषु अन्तर्भूतः चतुर्वर्णानां कृते ब्राह्मणानां कृते विहितेषु चतुर्षु कस्मिंश्चित् एकस्मिन् आश्रमे स्यात्। क्षत्रियाणां कृते विहितानां त्रिसृषु कस्मिंश्चित् अन्यतमे आश्रमे स्थितः स्यात्। और वैश्यानां कृते विहितस्य कस्मिंश्चित् एकस्मिन् आश्रमे स्थितः स्यात्। और शूद्राणां कृते गृहस्थाश्रमे स्थितः स्यात्। ते भवन्ति वर्णिनः आश्रमिणः। वर्णाश्रम दृढरतिः अर्थात केवलं स्वयं तो कश्चित् वर्णम् आश्रमं वा समाश्रित्य तिष्ठेदेव, किन्तु वर्णाश्रमधर्मे अपि यस्य दृढरतिः स्यात् आस्था स्यात् चिरायन्दिरार्ति यः स्थिरं लक्ष्मीं प्राप्तुमिच्छति सः एवं विधः स्यात्। तो अत्र यदा किं वर्तते यज्ञेन कल्पन्तां रुद्र्याम् आगच्छति न वा? तो यज्ञेन कल्पन्तां ये मंत्रानुष्ठाने नैव आढ्यः बुभूषति श्रियः कृपां प्राप्तुमिच्छति तस्य कृते एवं विधाः नियमः वर्तते। यः एवं न इच्छति तस्य कृते कश्चित् व्यापारं वा कुर्यात् अन्येन केनचित् वाणिज्यवृत्त्या वा श्रियं लक्ष्मीम् उपार्जयेत् तस्य कृते ये वर्णाश्रमरीतिः इत्यादि तत्र एवमपि भवति। तर्हि ये इदानीं ये आढ्याः सन्ति तैः किं ते सर्वेपि अनुरूपा भवन्ति किम्? तत्र ये केवलं मन्त्रैकशरणाः भगवत्या एव किं तत्र स्मर्यते भवता भवि पठिष्ये यस्य कनकधारास्तोत्रं जी जी स्वामी चरण। न स्मर्यते। अंगम हरे बुलग भूषणमाश्रयन्ति भृङ्गागणेव मुकुलाभरणं तमालमुर्वे खिलविभूतिरपायलीला तद्यादयानुप्रवणो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममुपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः भगवत्याः श्रियः अम्बुवाः अस्मिन् विहङ्गमशिशौ विपन्ने दीनहीने अतीव विपन्ने शिशौ भगवत्याः कृपया कथञ्चित् उद्धारस्य। तो ये एतदैकशरणाः सन्ति भगवत्याः शरणापन्नाः तेषां कृते एवं यतो हि भगवती मलीमसं यद्वा दुराचारपरायणं यद्वा विष्णुदीक्षः इति इत्यादिषु यः न भवति तेषु भगवत्याः कृपा न भवति। तो एवं विधानां भवति इन्दिरार्थी। अन्ये ये जप कर्षणादिभिः वणिक्वृत्त्या व्यापारादिभिः वित्तमुपार्जयति ते भवन्तु न मृच्छापि आढ्याः भवन्ति न वा? मृच्छापि एतान् नियमान् यैः नियमान् ये न पालयन्ति तादृशां म्लेच्छादयः अपि आढ्याः उपलभ्यन्ते। एवं वर्णाश्रमदृढरतिः इन्दिरार्थी स्यात् श्रीमन्त्रभक्ताः गुरोः सकाशात् मन्त्रम् अवाप्य सितविष्णुदीक्षः। अत्र विष्णुदीक्षायाः अनिवार्यत्वं वैष्णवत्वात् प्रकरणस्य सितविष्णुदीक्षः श्रीसूक्तजापि सितति सुशीलः।
यः चिरम् इन्द्रियार्थी भवति यद्वा स्यात् चिरम् इन्द्रियार्थी नित्य लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं तत्र अनपगामिनीं श्रियं तत्र पूर्णाम् अप्रवर्तिनीं श्रियं प्राप्नोति। उपनिषत्सु अपि कयाचित् उपासनया पूर्णाम् अप्रवर्तिनीं श्री प्राप्यते। पूर्णत्वं भवति अप्रवर्तिनी अपि श्री। अत्र श्रीसूक्ते तु लक्ष्मीम् अनपगामिनीं श्रियं यः इच्छति स श्रीमन्त्रस्य भक्तः स्यात्। विष्णुदीक्षाम् अर्थात् विष्णोः शरणापन्नः स्यात्। श्रीसूक्तस्य जपे तस्य बुद्धिः श्रीसूक्तं जपेत्। सितधिः निर्मलबुद्धिः शुद्धन्तःकरणः स्यात् सुशीलः। वचोभिः कर्मणा मनसा वाचा तस्य नियत शील किं भवति तत्र शील सदाचारादि संपन्न स्वदारतुष्टः परपर्योषित परदाराभिधर्षणेन अपि श्री अपगच्छति। मितभाषणाशी मितभाषी स्यात् और मितम् अश्नीयात् स्वल्पम् अश्नीयात्। लोकप्रिय स्यात् चिरमिन्दिरार्थी अत्र स्यात् चिरमिन्दिरार्थी अस्य द्विविधो अर्थः वर्तते। एवं भूत्वा इंदिरार्थी एवं स्यात्। द्वितीयो अर्थः चिरम् इन्द्रियार्थी यः इन्द्रियार्थी स श्रीमन्त्रभक्तः भवति विष्णुदीक्षां प्राप्नोति श्रीसूक्तजपे तस्य मतिर्भवति सितधिः भवति सुशीलः भवति स्वदारे परितुष्टः भवति यतो हि तस्य योषित अपि लक्ष्मी सदृशा भवति अतएव अन्य परियोषितादिषु तस्य मतिरेव न गच्छति। मितभाषी मिताशी लोकप्रियः इन्द्रियार्थी एवं विधः भवति इत्यस्य अर्थान्तरोः। अत रमा भुवनेषु मनो भवै त्रिपुटसंज्ञकमन्त्रमुदीरितं सकलवर्गफलाप्ति यशस्करं जगतिरञ्जनदं कविताकरम्। श्रियः एक लक्ष्मी भवति। द्वितीयः भवति श्रीं ह्रीं श्रीं कमले कमलाय मंत्रः भवति। ये श्रीचक्रस्य पंचकोशां वा पंचपादिका भवति। पंचपादिका मंत्रेषु एकः लक्ष्मीपादिका द्वितीया भवति श्रीं ह्रीं श्रीं कमले कमलालये तृतीया भवति त्रिपुटा त्रिशक्तिलक्ष्माम्बा। इदानीं त्रयोदशमे पटले त्रिशक्तिलक्ष्माम्बायाः निरूपणं भवति। तत्र रमाश्री भुवनेश्वरी ह्रीं मनोभवः क्लीं श्रीं ह्रीं क्लीं त्रिशक्तिलक्ष्म्यै नमः इति ये श्रीविद्या क्रमेपि अस्य मन्त्रस्य आराधना क्रियते। स्वतन्त्र उपासनौ अत्र अस्मिन् पटले प्रपञ्चसारे अस्य विस्तारः भविष्यति। तत्स्व विचारयिष्यामः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावभास। नारायण नम्यन्ते स्वामीच नमो नारायण प्रणम्यन्ते स्वामीचरण नारायण नारायण स्वामीचरण नारायण नारायण प्रणम्यन्ते संपदा पुढचा प्रणाम